पुष्पवर्णाभां सुप्रतिष्ठां सुलोचनां नवयौवनसम्पन्नां सर्वाभरणभूषितां सुचारुदर्शनां तद्वत् पीनोन्नतपयोधरां त्रिभङ्गस्थानशंसधानां महिषासुरमर्दिनी मृणालायतशंस्पर्शदशबाहो समन्वितां त्रिशूलं दक्षिणधेयं खड्गं चक्रं क्रमादधत् तिक्रवाणं तथा शक्तिं दक्षिणेषु विचिन्तये एकतं पूर्णचापं च पाशमङ्कुशमेव च घण्टाम्बापरशुम्बापि वामतत्सन्निवेशये अधस्थानमहिषं तद्वत् दिशिरश्कं प्रदर्शये रक्तरक्तीकृताङ्गं च रक्तविस्फुरितेशनं वेष्टितनागपाशेन भ्रूकुटिभीषणाननम् किञ्चित् दुर्धं तथा वामङ्गुष्ठं महिषोपरि देवस्तु दक्षिणं पादं समं सिंहोपरि स्थितं स्तूयमानं च तद्रूपमवरत् सन्निवेशये प्रसन्नवदनां देवीं सर्वकामफलप्रदाम् पूर्णचण्डा प्रचण्डा शरचण्डोदा चण्डनायिका चण्डा चण्डवती चैव चण्डरूपातिचण्डिका आविशक्तदृष्टानि सततं परिवेष्टितं चिन्तये जगदाम् धात्री धर्म